श्रीगुरुस्तोत्रम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुमिलितं येन तस्मै श्रीगुरुवे नमः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो गुरुर महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरम् तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः चिन्मयं व्यापि सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरुवे नमः चैतन्यशाश्वतशान्तो व्योमातीतो निरञ्जनः बिन्दुनारकलातीतः तस्मै श्रीगुरुवे नमः ज्ञान शक्ति समारूढ़ हा तत्वमाला विभूषिता भुक्ति मुक्तिर प्रदाता चा तस्मयः श्रीगुरुविन्महा अनेक जन्म सम्प्राप्ता कर्मबंध विदाहिने आत्मज्ञान प्रदानेन तस्मै श्री गुरुवे नमः धन्यवाद मतलब।